ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः। मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः। मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः। मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः। मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः। मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः। मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः। मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः। मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः। मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः। मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः। मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः। मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः। मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः। मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः। मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः। मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः।
विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः
विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः
धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः ॐ सर्वबाधाविनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः ॐ सर्वबाधाविनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः ॐ सर्वबाधाविनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः ॐ सर्वबाधाविनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः ॐ सर्वबाधाविनिर्मुक्तो धनधान्यः